ॐ देवसत्त्वा सवितुः प्रसवे अश्विनोर्माभ्यां पूष्णो हस्ताभ्यां। ॐ मधुमातारितायते मधुगिरन्ति सिन्धवः माघ्रीणः सन्तवो गतीः मधुरक्तमुतो घसो मधुमत्पार्थिवघोरजः मधुद्यौरसुनः पिता मधुमानो वनस्पतिर्मधुमा अस्तु सूर्यः माध्वीगावो भवन्तु नः। मधुमधुस्नानं शुद्धोदकं समर्पयामि। ॐ देव सत्त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां। शर्करा स्नानम्। ॐ अपागुं। रससयोरससम्भो गृणायुधमुपयामि गहीतो गृहीतोऽसीन्द्राय त्वा जुष्टं गृहामि घते योनिरिन्द्राय त्वा जुष्टतमम्। ॐ देव सत्त्वा सवितो प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम्। ॐ पञ्चनद्याः सरस्वतीमपि यन्ति ससरोदसः सरस्वती तु पञ्चदासो देशे भवत्सरिता। ॐ पञ्चामृतं मया नीतं वयोदधिकृतं मधु शर्कराय समायुक्तं स्नानार्थं प्रतिक्रियता। ॐ शुद्धबालाः सर्वशुद्धबालो मणिबालस्तयाश्विनाः श्वेताः श्वेताक्षोरुणस्ते रुद्राय पशुपतये करणाय मायालिप्ता रुद्रा नभो रूपा पारयन्याः। शुद्धोदकं समर्पयामि। अङ्गप्रंशनं समर्पयामि। पुनः पुष्पास्नोपरि संस्थाप्य तदवस्तरं समर्पयामि। ॐ सुवासाः परिवीतयागादसुश्रियान् भवति जायमानः मन्दिरासः कवयं नयन्ति। स्वाद्यो मनसा देवयन्ताः। ॐ श्रीगणेशम्बिकाभ्या नमः। ॐ यज्ञोपवीतं नो प्रजामि यज्ञोपवीतं ते आत्मनीयं जलं समर्पयामि। गन्धः। ॐ त्वं गन्धर्वाय गणस्वामिन्द्रस्वां बृहस्पतिः त्वामोघते सोमो राजा। विद्वान् चक्षमादमुच्यत। ॐ श्रीगणेशम्बिकाभ्यां नमः। गन्धं समर्पयामि। अक्षतान्। ॐ अक्षन्नमी वदन्तः प्रियायतो गत हस्तो गत सवानमो विप्राणिष्ठया मदीयो यान्विन्द्रते हरे। ॐ औषधिः प्रतिमा दत्तं विश्वपतिः प्रसोवरीः अश्वा इव सलित्वरी ईरुदाः पारनिष्णवाः। श्रीगणेशम्बिकाभ्यां नमः। पुष्पं पुष्पमालां समर्पयामि। समर्पयामि। गुरुवाङ्कुरान् ॐ काण्डात् काण्डात् परोहन्ति परुगः परुगस्वरी एवानो दोर्भे प्रतनु सहस्रेण शतेन च। सुगन्धि द्रव्यम् ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्। सुगन्धि द्रव्यं समर्पयामि। सिन्दूरम्। ॐ सिन्दौरिव प्रातग्नेशो गणासो वातप्र। प्रमियः पदयन्ति यवाः घृतस्य धारा अरुगो नमाजि काष्ठाभिन्दन्नोर्मिभिः बिन्दमानः सिन्दूरं समर्पयामि धूपं दीपं ॐ ब्राह्मणोऽस्य मुखमासीत् बाहोरायण्यः कृतः ओरोधसयद्वेषः पद्भ्यागुं शूद्रो अयायत चन्द्रमा मनसो यातचक्षोः सूर्यो अयायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरयायत धूपं दीपं दर्शयामि हस्तौ प्रक्षालय नैवेद्यम् ॐ नाभ्यायासीदन्तर्क्षगुं गन्धर्क्षगुं समवर्तत पद्भ्यां ॐ श्रोत्रां तथा लोका अकल्पयन्ना नैवेद्यं न वेदयामि ग्रासमुद्रां प्रदर्शयेत् ॐ प्राणाय स्वाहा प्राणाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा स्वाहा येन मुद्रां प्रदर्शयेत् ग्रासमुद्रां प्रतिकृत्य नैवेद्यान्ते आत्मनीयं जलं समर्पयामि ऋतुफलानि वा ॐ जाः फलिनीर्जाः फलाः पुष्पाजा च पुष्पणी बृहस्पति प्रसूता प्राणो मञ्चन्तगोहसः ॐ श्री ॐ यद्गुरुवीणामिका देवायज्ञमतन्वत वसन्तो स्यासीताय ग्रीष्म इत्मः शारदविः ताम्बूलपत्राणि समर्पयामि द्रव्यदक्षिणाम् ॐ हिरण्यगर्भाः समावर्तनाग्रे भूतस्य यातः प्रतिरेक आसीत् सदादार पृथिवीं द्यामुतेम कस्मै देवाय हविखा विदेम द्रव्यदक्षिणां समर्पयामि। ॐ तदाहम् आरार्तिक्यम् हरिः ॐ मायिदगुं नविः प्रजननं मे असुदशवीरगुं सर्वगणगुं स्वस्तरे आत्मसनि आत्मसनि पशुसनि लोकसन्यभयसनि अग्निं प्रयां बहुलां मे करोत्वन्नो पयोरेतु अस्मासु दत्त। जय गणेश जय गणेश जय गणेश देवा माता जगी पार्वती पिता महादेवा एकदंत दयावंत चार भुजाधारे माथे सिंदूर सोहे मुसे की सवारे जय गणेश जय गणेश जय गणेश देवा माता जगी पार्वती पिता महादेवा अंधन को आंख देत कोड़िन को काया भांजन को पुत्र देत निर्धन को माया जय गणेश जय गणेश जय गणेश देवा माता जगी पार्वती पिता महादेव देवा हार चढ़े फूल चढ़े और चढ़े मेवा लड्डुअन का भोग लगे संत करे सेवा जय गणेश जय गणेश जय गणेश देवा माता जगी पार्वती पिता देवा दीनन के लाज रखो शंभु सुतवारे कामना को पूरा करो जाऊं बलिहार हरे जय गणेश जय गणेश जय गणेश देवा माता जगी पार्वती पिता महादेवा जो तेरा ध्यान करे ज्ञान मिले उसको छोड़ तुझे और भला जाऊं मैं किसको जय गणेश जय गणेश जय गणेश देवा माता जगी पार्वती पिता महादेवा हे नाथ कृपा करो कष्ट हरो मेरा मैं तेरा दास प्रभु तू है मेरा देवा जय गणेश जय गणेश जय गणेश देवा माता जगी पार्वती पिता महादेवा माता जगी पार्वती पिता महादेवा। देविकाभ्यां नमः। कर्पूरारात्मिक्यं समर्पयामि। जजेन शीतजीकरणं देवादिवन्दनम् आत्मादिवन्दनं हस्तो प्रक्षालय। मन्त्रपुष्पाञ्जलिः। हरिः ॐ माननेन यज्ञमययन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते अनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। ॐ सुभगाय च विद्महे विद्महे कमलमालाय धीमहि तन्नो गौरी प्रचोदयात्। ॐ श्रीगणेशं अंबिकाभ्यां नमः। मन्त्रपुष्पाञ्जलिं समर्पयामि। परिक्रमा। बैठे बैठे भगवान की तीन परिक्रमा करेंगे। ॐ तीर्थानि प्रचरन्ति श्रीकाहसानि गङ्गिनः देहागो सहस्रजोजनेव तन्वो निधन्वसे। ॐ श्रीगणेशम्बिकाभ्यां नमः। परिक्रमां समर्पयामि। समर्पयामि। विशेष अर्घ्य। ॐ रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षक भक्तानां अभयं त्राता भवर्णवान् जय मातृकृपा सिन्धो क्षणमातुराग्रज प्रभो वरदस्त्वं वरमदेहि वाञ्छितं वाञ्छितार्थद अनेन सफल अर्घेण फलदोऽस्तु सदा मम। ॐ रिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। विशेष अर्घ्यं समर्पयामि। समर्पयामि। ॐ गतं दुःखं गतं पापं गतं दारिद्र्यमेव च आगता सुख संपत्ति पुण्यो हव तव दर्शना। श्रीगणेशम्बिकाभ्यां नमः। तो प्रणाम करें भगवान गणेश भगवती गौरी माता को। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगदिताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्व। बोलिए गणपति महाराज की जय। भगवती गौरी मैया की की जय। अनेन पूजनेन श्री गौरी गणेशाः प्रीयतां नमः। बोलिए यज्ञ भगवान की की जय। दोषमातृकाणाम् आवाहनम्। ॐ गौरजे नमः। ॐ पद्माये नमः। ॐ शचये नमः। ॐ मेधाये नमः। ॐ सावित्रये नमः। ॐ विजयाये नमः। जयाये नमः। ॐ देवसेनाये नमः। ॐ स्वदाये नमः। स्वाहाये नमः। ॐ मातृये नमः। ॐ लोकमातृये नमः। ॐ अरिष्टये नमः। ॐ पुष्टये नमः। ॐ तुष्टये नमः। ॐ आत्मन् कुलदेव्यै नमः। ॐ मनो ज्योतिर्युगदामायस्य बृहस्पतिर्यमिमं तनो द्वारिष्ठं जयगुं समिमं ददातु विश्वे देव सैव मादयन्तामो प्रतिष्ठ। ॐ गौर्यादि षोडशमातृकेभ्यो नमः। पादयो पाद्यं हस्त्योर्घ्यं मुखे आचमनीयं सर्वाङ्गे स्नानीयं समर्पयामि। एष गन्धा इमे अक्षिताः इमानि पुष्पाणि समर्पयामि। नैवेद्यं नवेदयामि। प्रार्थयामि। ॐ गौरी पद्मा शची मेधा सावित्री विजया जया देवसेना सुरा स्वाहा मातरो लोकमातरा इति पुष्टि सदा तुष्टि आत्मना कुलदेवता गणेशेन नालिकाजित भृत्यो पूजा च षोडश गौर्यादि षोडशमातृकेभ्यो नमः। देहि मे सौभाग्यम् आरोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जहि। ॐ गौर्यादि षोडशमातृकेभ्यो नमः। ओंकार पञ्चोङ्काराणाम् आवाहनम्। ॐ ओमकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिना कामिदं मोक्षिदं चैव ओमकाराय नमः। ओमकारम् आवाहयामि स्थापयामि। ॐ श्री सती लक्ष्मी जपत्न्या अहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातं ईशान्यखानमुं मयि सर्वलोकं मयि ॐ श्रियै नमः। श्रीम् आवाहयामि स्थापयामि। ॐ ब्रह्मज्ञानं प्रथमं पुरस्तादिसीमतः सुरुचो वेनयावः सपत्न्या उपमा अस्य विष्टाः शतस्य जोनिमतस च विवाह। ॐ ब्रह्मणे नमः। आवाहयामि स्थापयामि। ॐ इदं विष्णुर्विक्रमे त्रेदानि ददे पदं समूढमस्य पाकुं सुरे स्वाहा। ॐ विष्णवे नमः। विष्णुम् आवाहयामि स्थापयामि। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात्। ॐ रुद्राय नमः। आवाहयामि स्थापयामि। ॐ मनो ज्योतिर्जुगतामायस्य बृहस्पतिर्नमिमं तनो त्वरितं जयगुं समिमं ददातु विश्वे देवा सह्यमादयन्तामो प्रतिष्ठ। ॐ पञ्चोङ्कारेभ्यो नमः। पादयो पाद्यं हस्त्योर्घ्यं मुखे आचमनीयं सर्वाङ्गेषु स्नानीयं समर्पयामि। एष गन्धा इमे अक्षिताः इमानि पुष्पाणि समर्पयामि। वस्तरम् औद्युवासुवासः परिवीतयागातश्रेयान् भवति याजमानः तन्दिरासः कपयोन्नयन्ति स्वाद्यो मनसा देवयन्ताः। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापति सहजं पुरस्तात् आयुषमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं ते आत्मनीयं जलं समर्पयामि। गन्धः ॐ त्वां गन्धर्वाय भगन स्वामिन्द्र स्वां बृहस्पतिः त्वामोखदे सोमो राजा विद्वान् चक्षमादमुच्यत। ॐ वक्षन्नमेव दन्तः प्रियाय दोघत हस्तोगत सवानमो विप्राणविष्टयामधियो यान्विन्द्रते हरिः। ॐ औषधिः प्रतिमो त्वं वृषभतीः प्रसोवरीः अस्वा इव सरित्वरी वीरुदा पारिजिष्णवः। काण्डात् काण्डात् परोहन्ति परुगः परुगस्परि एवानो दोर्भे प्रतनु सहस्रेण शते न च। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतात्। ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुरायण्यः कृताः ओरो तदस्य यद्वैषः पदव्याङ्गं श्रोत्रो आयायत। चन्द्रमा मनसो जातचक्षोः सूर्यो आयायत श्रोत्राद्वायु च प्राण च मुखादग्निरजायत। रूपं दीपं दर्शयामि। हस्तौ प्रक्षालय नैवेद्यम्। ॐ नाभ्यायासीदन्तर्क्षगं दन्तर्क्षगं समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रां तथा लोकमकल्पयन्। नैवेद्यं न वेदयामि। नैवेद्यान्ते ग्रासमुद्रां प्रदर्शयेत्। प्राणाय स्वाहा। प्राणाय स्वाहा। ज्ञानाय स्वाहा। उदानाय स्वाहा। समानाय स्वाहा। आत्मनीयं जलं समर्पयामि। ऋतुफलानि समर्पयामि। मुखवासार्थे ताम्बूलपत्राणि समर्पयामि। ॐ यतो देवा यमतन्वत वसन्तो स्यासीदायन्द्रिग्मः शारदभिः। ताम्बूलपत्राणि समर्पयामि। द्रव्यदक्षिणां समर्पयामि। ॐ हिरण्यगर्भः समावर्तदाग्रे भूतस्य जातः पतिरेकयासीत सदा दारपृथ्वी द्यामुते मा कस्मै देवाय हविखा विधिम्। द्रव्यदक्षिणां समर्पयामि। मन्त्रपुष्पाञ्जलिः। ॐ जैनेन यज्ञमययन्त देवासानि धर्माणि प्रथमान्यासन्न देहनाग महिमानः सजयन्त्र यत्र पूर्वे सद्यः सन्ति देवाः। ॐ पञ्चोङ्कारेभ्यो नमः। मन्त्रपुष्पाञ्जलिं समर्पयामि। परिक्रमां समर्पयामि। ॐ ये तीर्थानि प्रचरन्ति श्रीकाहस्तानि गङ्गिनः देहागुं सहस्रयोजने वदन्वानि तन्मसि। परिक्रमां समर्पयामि। प्रार्थयामि। ॐ ब्रह्मा देवीश्च गायत्री तथा गोवर्धनेश्वरा पृथिवी यज्ञपतिश्चैव पञ्चोङ्कारं नमाम्यहम्। ॐ पञ्चोङ्कारेभ्यो नमः। अनेन पूजनेन पञ्चोङ्काराः प्रीयतां नाम। कुलदेव पूजन। ॐ सर्वेभ्यो कुलदेवेभ्यो नमः। पादयो पद्यं हस्त्योरर्घ्यं मुखे आचमनीयं सर्वाङ्गे सुस्नानीयं समर्पयामि। गन्धं समर्पयामि। ॐ त्वां गन्धर्वाय गणस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोगते सोमो राजा विद्वान् दक्षमादमुच्यत। गन्धं समर्पयामि। अक्षतान् पुष्पाणि समर्पयामि। ॐ औषधिः प्रतिमो दब्धं पुष्पवतीः प्रसोवरीः अस्वा इव सरिद्वरि वीरुदः पारजिष्णवः। पुष्पं पुष्पमालां समर्पयामि। धूपं दीपं दर्शयामि। ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृता ओरो तदस्य यद्वैषः पदव्याङ्गुं शूद्रो आयायत। धूपं दीपं दर्शयामि। हस्तौ प्रक्षालय नैवेद्यम्। ॐ नाभ्यायासीदन्तरिक्षगुं शीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिदिशा श्रोत्रं तथा लोकमकल्पयन्। नैवेद्यं न विदधामि। नैवेद्यान्ते आत्मनीयं जलं समर्पयामि। ऋतुफलानि समर्पयामि। मुखवासार्थे ताम्बूलपत्राणि समर्पयामि। द्रव्यदक्षिणां समर्पयामि। प्रार्थयामि। ॐ कुलहनां शुभदा शान्ता सर्वदा कुलवर्धना आयुर्बलं यशो देहि कुलदेव नमोऽस्तु ते। ॐ सर्वेभ्यो कुलदेवेभ्यो कुलदेवेभ्यो नमः। अनेन संक्षिप्तपूजनेन कुलदेवताः प्रीयतां न मम। हनुमध्वजा पूजनम्। ॐ हं हनुमतये नमः। हनुमध्वजाय नमः। गन्धाद्योपचारेः पूजनं समर्पयामि। गन्धापुष्पाणि समर्पयामि। नैवेद्यं निवेदयामि। ॐ शिवध्वजाय नमः। गन्धाद्योपचारेः पूजनं समर्पयामि। गन्धापुष्पाणि समर्पयामि। नैवेद्यं निवेदयामि। प्रार्थयामि। डंडा ले। ॐ हं हनुमतये नमः। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। ॐ हं हनुमतये नमः। श्री गुरु चरण सरोज रज निज मन मुकुर सुधारी। बरनउँ रघुबर बिमल जसु जो दायक फल चारि। बुद्धिहीन तनु जानिके सुमिरौं पवन कुमार। बल बुद्धि विद्या देहु मोहि हरहु कलेश विकार। सियावर राम जय जय राम मेरे प्रभु राम जय जय राम। जय हनुमान ज्ञान गुण सागर जय कपीस तिहु लोक उजागर। राम दूत अतुलित बल धामा अंजनी पुत्र पवन सुत नामा। महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी। कंचन वरण विराज सुबेसा कानन कुंडल कुंचित केसा। हाथ वज्र और ध्वजा विराजे कांधे मूज जनेऊ साजे। शंकर सुवन केसरी। चंद, तेज प्रताप महाजगवंद। विद्यावान गुणी अति चातुर, राम काज करिवे को आतुर। प्रभुर चरित सुनिवे को रसिया, राम लखन सीता मन बसिया। सूक्ष्म रूप धरि सियहि दिखावा, बिकट रूप धरि लंक जरावा। भीम रूप धरि असुर संहारे, रामचंद्र के काज सवारे। लाए सजीवन लखन जियाए, श्री रघुवीर हरषि उर लाए। रघुपति कीन्ही बहुत बड़ाई, तुम मम प्रिय भरत सम भाई। सहस बदन तुमरो जस गावे, अस कहि श्रीपति कंठ लगावे। सनकादिक ब्रह्मादि मुनीसा, नारद शारद सहित अहीसा। यम कुबेर दिगपाल जहांते, कवि कोविद कहि सके कहांते। तुम उपकार सुग्रीवहि कीना, राम मिलाए राजपथ दीना। तुमरो मंत्र विभीषण माना, लंकेश्वर भय सब जग जाना। जुग सहस्र जो जन पर भानु, लील्यों ताहि मधुर फल जानु। प्रभु मुद्रिका मेलि मुख माहि, जलधि लांघ गए अचरज नाहि। दुर्गम काज जगत के चेते, सुगम अनुग्रह तुमरे तेते। राम दुआरे तुम रखवारे, होत न आज्ञा बिनु पैसारे। सब सुख लहे तुम्हारी शरणा, तुम रक्षक काहू को डरना। आपन तेज समारो आपे, तीनों लोक हांकते कांपे। भूत पिशाच निकट नहीं आवे, महावीर जब नासे रोग हरे सब पीरा। जपत निरंतर हनुमत बीरा, संकट ते हनुमान छुड़ावे। मन क्रम बचन ध्यान जो लावे, सब पर राम तपस्वी राजा। तिनके काज सकल तुम साजा, और मनोरथ जो कोई लावे, सोई अमित जीवन फल पावे। चारों जुग परताप तुम्हारा है, प्रसिद्ध जगत उजियारा। साधु संत के तुम रखवारे, असुर निकंदन राम दुलारे। अष्ट सिद्धि नौ निधि के दाता, असवर दीन जानकी माता। राम रसायन तुमरे पासा, सदा रहो रघुपति के दासा। तुमरे भजन राम को पावे, जन्म जन्म के दुख बिसरावे। अंत काल रघुबर पुर जाहि, जहाँ जन्म हरि भक्त कहाई। और देवता चित्त न धरहि, हनुमत सेई सर्व सुख करहि। संकट कटे मिटे सब पीरा, जो सुमिरे हनुमत बलबीरा। जय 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 हनुमान गोसाई, कृपा करो गुरुदेव की नाई। जो शत बार पाठ कर कोई, छूटहि बंदी महा सुख होई। जो जय पढ़े हनुमान चालीसा, होए सिद्धि साखी गौरीसा। तुलसीदास सदा हरि चेरा, कीजे नाथ हृदय मारे। पवन तनय संकट हरण, मंगल मूर्ति रूप। राम लखन सीता सहित, हृदय बसो सुर भूप। सियावर रामचंद्र मेरे प्रभु राम जय जय राम। निश्चय प्रेम प्रतीति ते विनय करे हनुमान। तेहि के कारज सकल शुभ सिद्ध करे हनुमान। सियावर राम जय जय मेरे प्रभु राम जय जय राम। लाल देह लाली लसे अरु धर लाल लंगोर। वज्र देहि दानव दलन, जय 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 कपिसूर। सियावर राम जय जय राम मेरे प्रभु राम जय जय राम। दया के नाम जय जय राम। बोलिए हनुमान जी महाराज की, शंकर भगवान की, श्री सीताराम चंद्र भगवान की जय। भगवती दुर्गा मैया की जय। अनेन पूजनेन पाठेन हनुमद्देवताः प्रीयतां नमः। पाप घटदान। संकल्पः। ॐ विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अधिश्रीब्राह्मणोऽनुद्धिये प्रारार्धे श्रीश्वेद्भाराकल्पे तत्सध्यमासनमासोत्वे पवित्रे पौषमासस्य कृष्णे पक्षे एकादशम्यायां शुभपुण्यतिथौ अमुक नक्षत्रयोकरणमुहूर्तोपेतायां वत्सगोत्रोत्पन्नाः युगेन्द्र शास्त्री जी महाराजानां सपत्नीकोऽहं रेखादिव्याः सपत्नीकोऽहम् आत्मा सपुत्रस्य सुशांत शर्मोऽहं सर्वेषां कल्याण कामण्योऽहं महाविष्णुयागकर्मणि साङ्गतारथम् अद्य प्रथम दिवसे गणपति पूजन पूर्वकं मम समस्त जन्मार्जितं भाङ्मनः कायकृत महापापकोपादि समस्त पापक्षय कामाः पाप घट दानगत्वेन कर्मम् अहं भयं सम्भूय कुर्मः। कलशस्थापनम्। ॐ महिद्यौ पृथ्वी जनाइमां जज्ञामवीक्षितामां विकृतानो हरिं। हाँ, थोड़े से चावल रखे नीचे। ॐ धान्यमसि धेनो हि देवानाय प्राणाय त्वोधानाय त्वाभ्यानाय त्वा दीर्घामणि प्रतिमायुगे धा देवो वा सविता हिरण्यपाणि प्रतिगृह्णाश्रेण पाणिना चक्षुषे त्वं महिनां वयोऽसि। कलशस्थापनम्। ॐ आजिग्रकलशं मया त्वा विषिन्नवः पुनरोढ निवतसानः सहस्रोक्षोरुधारा पयस्वतीः पुनरमा विशताग्रजी। जल डालें थोड़ा सा। ॐ वरुणस्योदं भनमसि वरुणस्य गं कर्णे सो वरुणस्य दरन्यसि। वरुण सरितन सतन मासी, वरुण सरितन सतन मासीत। चन्दनं ॐ त्वां गन्धर्वाय घनस्वामिन्द्रस्वां बृहस्पतिः त्वामोगदे सोमो राया त्वां क्षमाधमुच्यत। ॐ जा ओषधीः पूर्वायाता देवेभ्यः श्रीयुगं पुरा मणेनुनाम भृणागुं धामानि सप्त। ॐ काण्डात् काण्डात् परोहन्ति परुगः परुगस्परि। देवानां दोर्भे प्रतनो सहस्रेण शतेन च। ॐ अश्वथे भो निखदनं वर्णे भो वस्कृता भो भाजिकिरायत्पूरुगम्। ॐ पवित्रेस्तो वैष्णव्यो सवितुर्वः प्रसवोद्गुणाम्यशुद्रेण पवित्रेण सूरस्य रश्मिभिः तस्य देव। पवित्रपदे पवित्रभूतसेतकामः पुणेत च गेयम्। ॐ स्योना पृथिविनो विवानिक्षरा निवेशने यच्छानः सर्वसप्रदः। ॐ जाः भगिनीर्जा अफला पुष्पाया च पुष्पणीः बृहस्पति। मुञ्चन्त गुंहसः। ॐ परिभाजपति कविहव्यानक्रमीद ददरत्नानि दायुगे। ॐ हिरण्यगर्भः समवर्तदाग्रे भूतः स जातः पतिरेकयासीत्। सदाधार पृथिवीं द्यामुदेम कस्मै देवाय हविगा विधेम। ॐ सुजातो ज्योतिगा सह शर्म वरोधवा सदस्वावासो अग्ने विश्वरूपगुं संवयस्व विवासोः। ॐ पूर्णा दर्भिपरापद सपूर्णा पुनरापद वस्नेव विक्रीणा महैखमोर्जगुं। ॐ जाः फलिनीर्जा अफला पुष्पाया च पुष्पणीः बृहस्पति प्रसोदास्तानो मुञ्चन्त गुंहसः। ॐ अपां पदजे वं वरुणाय नमः। हरिः ॐ तत्त्वायामि ब्रह्मणा वन्दमानदाशास्ति यजमानो हविर्भिः अहेडमानो वरुणे हमोदर्शगुं समान आयुः प्रमोक्षीः। ॐ अपां पदजे भं वरुणाय नमः। तदतीर्थादि आवाहनम्। ॐ कलशस्य मुखे विष्णु कण्ठे रुद्रा समाश्रिता। मूले तस्य स्थितो ब्रह्मा मध्ये मातृणा स्मृता। कुक्षौ तु सागरः सर्वे सप्तदीपा वसुन्धरा। ऋग्वेदो यजुर्वेदो सामवेदो अथर्वण आङ्गे च सहिता सर्वे कलशन्तु समाश्रिता। अत्र गायत्री सावित्री शान्ति पुष्टि करी तदा आयन्तु देव पूजार्थं दुरिते क्षयकारकः। गङ्गे च जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलयस्मिन् सान्निधिं कुरु। सर्वे समुद्रा सरितीर्थानि जलदानना आयन्तु मम शान्त्यर्थं दुरिते क्षयकारकः। ॐ अपां पदति भं वरुणाय नमः। ॐ मनो ज्योतिर्युगकामाय बृहस्पतिरेणमिमं तनो समिम ददातु विश्वे देवास इह मादयन्तामो प्रतिष्ठ। ॐ अपां वदति भं वरुणाय नमः। पाद्यम् अर्घ्यम् आत्मनीयं स्नानीयं समर्पयामि। गन्धा पुष्पाणि समर्पयामि। प्रार्थनापूर्वकं नमस्करोमि। करोमि। ॐ पूर्णाशा पूर्णसङ्काशा पूर्णा सर्वे मनोरथा पूर्णकुम्भ प्रसादेन सर्वसिद्धिर्भविष्यति। ॐ भं वरुणाय नमः। तो पाप घट दान करेंगे, प्रायश्चित करेंगे अपने पापों का। यज्ञ यज्ञ के चार पांच विशेष अंग हैं। पाप घट दान, प्रायश्चित स्नान, प्रायश्चित हवन, दश महादान, पुण्य वाचन और नांदी श्रद्ध। ये पांच विशेष अंग हैं। तीन आज करेंगे, दो कल करेंगे। तो पाप घट दान करेंगे, तो जिन्होंने भी कोई पाप कर्म किए हैं, याद है, उनका प्रायश्चित करेंगे। याद कर दें। ॐ मनसा दुरित्वेन जन्मयः पातकं कृतं तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। ॐ वज्रता तिष्ठतः चापि कर्मणा यदुपार्थितं तत तिष्ठु घटे चास्मिन् गुरुदेव प्रसादतः। परस्वहरणेनापि पातकं यदुपार्थितं तत्तिष्ठतु घटे चास्मिन् चास्मिन् गुरुदेव प्रसादतः। स्वन्त्यध्यं पापं मनोवाक्यकर्षमं तत्तिष्ठतु घटे घटे चास्मिन् गुरुदेव प्रसादतः। रसं विक्रीतः पापं ब्रह्मजनमाणि सञ्चितं तत्तिष्ठतु घटे घटे चास्मिन् गुरुदेव प्रसादतः। क्षत्रधर्मबहीनेन क्षत्रजनमाणि यत्कृतं तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। वैश्यजन्माणि मया यद्घोरं पातकं कृतं तत्तिष्ठतु घटे घटे चास्मिन् गुरुदेव प्रसादतः। शूद्रजनमाणि यत्पापं सन्ततं समुपार्जितं तत्तिष्ठतु घटे घटे चास्मिन् गुरुदेव प्रसादतः। विश्वस्थं सुस्थिरं सुप्तं हत्वा यदुपार्जितं तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। शीतं शरणं प्रपन्नम् अक्षरावर्धितं जय तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। भोजने ब्राह्मणः दीनानि वन्धेर्यदुपार्थितं तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। ब्रह्मचारि श्रियन्ति रीत्या सञ्चितं मया तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। कन्यापर्विवाहे तु निबन्धेनाचरितं जय तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। पितृमातृवियोगेन बाधानां यदुपार्थितं तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। दम्पत्यप्रीतिषेधात् यत्कृतं पापं सञ्चितं तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। यः हरणेनैव यत्पापं समुपार्थितं तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। दुष्टसङ्गप्रसङ्गेन पापं जन्मयि सञ्चितं तत्तिष्ठतु घटे चास्मिन् गुरुदेव प्रसादतः। वस्त्रोपवस्त्रहरण्यथारोदने च तत्तिष्ठतु घटे गणे। चास्मिन् गुरुदेव प्रसादता। अध्वजातं प्रसादस्य निर्गुणचरणाशय तत्तिष्ठो गणे चास्मिन् गुरुदेव प्रसादता। सहस्रयादिसङ्घेन द्वेषाशदुपार्जितम्। तत्तिष्ठो गणे चास्मिन् गुरुदेव प्रसादता। हितोरथे समद्भूता पातकं सञ्चितं मया। तत्तिष्ठो गणे चास्मिन् गुरुदेव प्रसादता। राजस्त्रीकम्नेनैव पातकं सम्पितं तया। तत्तिष्ठो गणे चास्मिन् गुरुदेव प्रसादता। राज्ञो वन्त समुद्भूतं पातकं सञ्चितं मया। तत्तिष्ठो गणे चास्मिन् गुरुदेव प्रसादता। चौर्येण सञ्चितं पापं मनोवाक्यकर्षमं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। गणोन्मत्तं प्रमत्तं च हत्मन्यथा पुरा तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। परक्षेत्रापहरणात् पापं यत् सञ्चितं मया तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। अकामाया स्त्रियः चापि व्रतभङ्गेन यत्कृतं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। प्रतिश्रुतस्य दानेन यत्पुरा सञ्चितं मया तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। निष्केमश्रणे पापारोधनात् कृतं च मया तत्तिष्ठतो गणे गणे चास्मिन् गुरुदेव प्रसादता। प्रापपादिना पापं निशङ्केन कृतं च तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। एव द्विजप्रसादानां भञ्जनेन कृतं मया तत्तिष्ठतो गणे गणे चास्मिन् गुरुदेव प्रसादता। देवता प्रतिमा भङ्ग प्रमादेन कृतं च तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। आज्ञाभङ्गेन पूज्यानां तर्जनेन वरस्त्रया तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। विद्यावित्तवयोभिश्च वक्षणात्मादखण्डनात् तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। शारिकीशानम् अन्येषा पशुपक्षिणा तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। नीडादीना च हरणात् पापं मयार्जितं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। द्विजमित्र गुरुद्वेषा सञ्चितं यत् कीदृशं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। तीर्थे देवालय बण्णे विष्णुमूत्रकरणे च तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। लोकवेद विरुद्धस्य सेवनात् यदुपार्थितं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। साधूनाम् उपहासेन धर्मतल्लाश्च तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। गूढमाण तुलाभिश्च यत्पापं च मया कृतं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। कामात् क्रोधात् तथा लोभात् द्वेषात् साक्षी कृतं जया तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। बन्धिना सङ्गतं पापं जन्जन्मानि सञ्चितं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। खण्डनात् अवरोधेन मार्गेण पापं कृतं जया तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। विद्धो च मातृपित्रो केशवर्गयुतो मया सतर्थे अपि न पुष्टो तिष्ठतो तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। दृष्टमार्गे पुष्टोऽहं यन्यथात्मने अन्येन गच्छति मया पातकं यदुपार्जितं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। बलिनामध्वमर्जितो वन्दे मया तीर्थावं सङ्कल्पं पराधेतोपादता तत्तिष्ठतो तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। पुण्यकर्म कृतो साध वर्जिते वर्जितं तया तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। विद्यास्नानं प्रस्नानं निविघ्नं तत्पुराणया तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। पतिव्रता विभङ्गेन वदेन यदुपार्जितं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। कुमारी गमनोद्भूतं पातकं जन्मया कृतं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। अवक्षवक्षणात् पापं जन्मया पूज सञ्चितं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। आज्ञाभङ्गेन पूज्यानां तर्जनेन परिस्त्रया तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। ॐ इह जन्मानि यत्पापं ज्ञानं वशङ्करं परम् तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। उपाशोच कृतं पापं जन्मया दारुणं कृतं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। पराकाष्ठकीयेत्यूपे यन्मया सत्कृतम् अर्थितं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। दुष्टप्रत्यप्रतिग्रहोत्पन्नं कामलोभाद्विश्चियत तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। रजस्वल्या सङ्गेन पातकं जनामयार्थितं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। दिवा स्त्रीसेव्येनैव बाहुशोषणमार्जितं तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। याताख्यातेरणेकेश्च घण्टोऽयं सम्भृतो मया तत्तिष्ठतो गणे चास्मिन् गुरुदेव प्रसादता। पूर्वजन्मोत्तरोत्पन्ने एतज्जन्कृतेरपि तत्तिष्ठतो गणे चास्मिन् गुरुदेव गुरुदेवा प्रसादतः। हाँ। जो लोग पीछे बैठे हैं, कोई सिक्का डालना चाहते हैं तो पाप घटदान में एक एक सिक्का डाल दें। तो जो जानने हुए हमने पाप कर्म किए हैं, अनजाने हुए किए हैं, तो उनका प्रायश्चित कर दें। एवं घृतेन सितया वा प्रतिपादकं स्मरणेन घंटा पूर्णीय। बंद कर दें। कोई भी एक दो कार्यकर्ता पूजा स्थान में आ जाए, कार्यकर्ता लोग कोई भी उनमें से एक दो पूजा स्थान में आ जाए। जगदेव जी आ जाए, महाराज जी के पास आ जाए जगदेव जी। ॐ पापकलशाय नमः। गन्धाध्योपचारैः पूजनं समर्पयामि, गन्धापुष्पाणि समर्पयामि, नैवेद्यं नवेदयामि। अनेन कृतेन दानेन पापः महाविष्णोः प्रीयतां नमः। प्रणाम कर दें। ओम सर्वधर्म विमुक्तारो गोपतारा सकलाद्भिजा मम देहं संशुद्धिं कुर्वन्तु द्विजसत्तमा। मया कृतं महाघोरं ख्यातं ख्यातपातकं प्रसादा क्रियता महाशुवानुभ्या प्रयच्छत। ॐ पापकलशाय नमः। जगदेव जी महाराज जी के पास आ जाएं। ओम जय साधन भूताया विश्वस्य शरणागति करोमि यथा कन्या भवाभ्यो नमः। भूमिदानम् ओम छोड़ दे प्रणाम करें। शीतवातो शास्त्राणां लज्जाया रक्षणं परं देहालंकरणं वस्त्रं ततः शान्ति प्रगच्छति। धान्यदानं, धान का ध्यान करें। तत्सद्यमासानामासोत्प्रेमासे पवित्रे पौष मासे कृष्णे पक्षे एकादशम्यायां शुभ पंडितधौ शुभ नक्षत्रयो कर्ण मुहूर्तोपेतायां वत्स गोत्रोत्पन्नाः योगेंद्र शास्त्री जी महाराजानां सपत्नी कोहा सुपुत्र सहितस्य शर्मोहां विष्णु महायाकर्मणि संगतारथम इदं धान्यं प्रजापतिदेवतां समस्त पाप क्षय पूर्वकं शिवाफल भावति कामस्तुभ्यं संप्रददे। प्रणाम करें। सर्वदेव मयं धान्य सर्वोत्पत्ति करम हन प्राणिना जीवोपायम अतः शांति प्रजच्छमि। गुड़दान, गुड़ का ध्यान करें। तत्सध्यमासनमासोत्प्यमासे पुण्यपवित्रे पौषमासे कृष्णे पक्षे एकादशम्यायां शुभ पुण्यतिथौ शुभ नक्षत्रयो कर्ण मुहूर्तोपेतायां वत्स गोत्रोत्पन्नाः योगेंद्र शास्त्री जी महाराजानां सपत्नी कोहां सपुत्र सहितस्य विष्णु महायाकर्मणि सांगतार्थं मम समस्त पाप क्षय पूर्वकं गृहे सलक्ष्म्या संसिद्धि कामो इदं गुडं तुभ्यं संप्रददे। प्रणाम करें। ओम गुड़ इक्षुरसोद्भूतो मंत्राणां प्रणमो यथा दानेनामेतस्य परालक्ष्मी स्थिराग्रहे। स्वर्णदानं, सोने का ध्यान करें। ओम तत्सध्यमासनमासुत्वे पुण्यपवित्रे पौष मासे कृष्णे पक्षे अद्य एकादशम्यायां शुभ पुण्यतिथौ शुभ नक्षत्रयो कर्ण मुहूर्तोपेतायां वत्स गोत्रोत्पन्नाः योगेंद्र शास्त्री जी महाराजानां सपत्नी कोहा सपुत्र सहितस्य महाविष्णुया कर्मणि सांगतारथम्। मम समस्त पाप क्षय पूर्वकं शिव विष्णु पितृ प्रीति कामो इदं स्वर्णं तुभ्यहं संप्रददे। प्रणाम करी। ओम हिरण्य गर्भ गर्भस्थ हेम बीजं विभावसो अनंत पुण्यं फलदा अतः शांति प्रयच्छ मे। रजत दान, चांदी का ध्यान करें। ओम तत्सध्यमासनमासुत्वमासे पवित्रे पौषमासे कृष्णे पक्षे एकादशम्यायां शुभ पुण्य तथा शुभ नक्षत्र योग कर्ण मुहूर्तोपेतायां वत्स गोत्रोत्पन्नः योगेंद्र शास्त्री जी महाराजानां सपत्नी कोहं सपुत्र सहितस्य सुशांत शर्मोहं विष्णु महायाकर्मणि संगतारथ मम समस्त पापक्षय पूर्वकं शिव विष्णु पितृ प्रीति कामो इदं रजतं तुभ्यं संप्रददे। छोड़ दें, प्रणाम करें। ओम प्रीतिर्यतः पितॄणां च विष्णु शंकरयो सदा शिव नेत्रोद्भवं रौप्यम् अतः शांति प्रयच्छ मे। अथ लवण दान, नमक का ध्यान करें। ओम सध्यमासनमासुप्यमासे पवित्रे पौषमासे कृष्णे पक्षे एकादशम्यायां शुभ पुण्य तथा शुभ नक्षत्र योग कर्ण मुहूर्तोपीतायां वत्स गोत्रोत्पन्नः योगेंद्र शास्त्री जी महाराजानां सपत्नी कोहं रेखादिभ्याः सपत्नी कोहमात्मा सपुत्रस्य सुशांत शर्मोहं विष्णु महायाकर्मणि संगतारथ मम समस्त पापक्षय पूर्वकं शिव प्रीति कामो इदं लवणं सर्वरसोत्कृष्टं सोम देवतां तुभ्यहं संप्रददे। जल छोड़ दें, प्रणाम करें। ओम जस्मात् अन्नम रसा सर्वे नोत्कृष्टा लवणं विना शंभो प्रीति करम जस्मात् अतः शांति प्रयच्छ मे। तो जी 10 महादान किए हमने। ਕਿਹੜੇ 10 ਮਹਾਦਾਨ? ਜਿਹੜੇ ਅੰਤਿਮ ਸਮੇਂ ਕਰਾਣੇ ਆ। ਕੋਈ ਪਰਿਵਾਰ ਵਿੱਚ ਤਾਂ ਜ਼ਿਆਦਾ ਹੈ, ਅੰਤਿਮ ਸਮੇਂ ਕਰਾਣੇ ਅਸੀਂ। ਰੱਖੋ ਜੀ, ਦਾਣੇ ਵੀ ਰੱਖੋ, ਕੱਪੜੇ ਰੱਖੋ, ਭਾਂਡੇ ਰੱਖੋ, ਘਿਓ ਰੱਖੋ। ਇਹ ਉਹ ਦਸ਼ਮਾ ਦਾਨ। ਤੋ ਦਸ਼ਮਾ ਦਾਨ ਵਿੱਚ ਕਿਹੜਾ ਕਿਹੜਾ ਦਾਨ ਹੁੰਦਾ? ਪਹਿਲਾ ਗਊਦਾਨ, ਦੂਸਰਾ ਪ੍ਰਿਥਵੀ ਦਾਨ, ਜ਼ਮੀਨ ਵੀ ਦਾਨ ਕਰਨੀ ਚਾਹੀਦੀ ਇਨਸਾਨ ਨੇ ਜ਼ਿੰਦਗੀ ਵਿੱਚ ਇੱਕ ਵਾਰ ਥੋੜੀ। ਤਿਲੇ ਦਾ ਦਾਨ, ਘਿਓ ਦਾ ਦਾਨ, ਵਸਤਰ ਦਾਨ, ਧਾਨਯ ਮੁੰਜੀ ਧਾਨ, ਗੁੜ ਦਾ ਦਾਨ। ਗੁੜ ਦਾਨ ਕਰਨੇ ਕਰਨੇ ਜਿਹੜੇ ਲੋਕ ਆਖਦੇ ਭਈ ਸਾਡਾ ਕੋਈ ਪੈਸਾ ਨਹੀਂ ਰੁਕਦਾ, ਉਹਨੇ ਗੁੜ ਦਾਨ ਕਰਨਾ ਚਾਹੀਦਾ। ਗੁੜ ਦਾਨ ਕਰਨੇ ਕਰਨੇ ਘਰ ਵਿੱਚ ਲਕਸ਼ਮੀ ਦੀ ਸਥਿਰਤਾ ਹੁੰਦੀ। स्वर्ण दान, सोने का दान, चांदी दान। चांदी दान करने से पितर लोग प्रसन्न होते हैं। ਜਿੰਦੇ ਪਿਤਰ ਰੁਸ਼ਟ ਹੋਏ ਦੇ ਹੋਣ, ਉਹਨੇ ਚਾਂਦੀ ਦਾ ਦਾਨ ਕਰਨਾ ਚਾਹੀਦਾ। और अंतिम है लवण, नमक का दान। ये 10 महादान है। तो ये 10 महादान किए हैं हमने। सभी लोग जो पीछे बैठे हैं, जो भी दक्षिणा आप दे सकते हैं, आगे सुशांत जी के पास भेज दें थोड़ी थोड़ी दक्षिणा, तो प्राश्चित कर 10 महादान दान प्रतिष्ठा संकल्प करवा देंगे हम। ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया ब्रह्माणस्य अतिश्री ब्राह्मण द्वितीय प्रारार्धे श्री देवस्मन्वन्तरे अष्टाविष्टित्मे युगे कलियुगे कलिप्रथम चरणे भूलोके जम्बुद्वीपे भारतवर्षे भारतखण्डे आर्यावर्तान्तर्गतदेशे कुमारिका क्षेत्रे बुद्धवतारे षष्ठी संवत्सराणां मध्ये कालयुक्तनाम्नि संवत्सरे उत्तरायणे सूर्ये दक्षिणायने चन्द्रे महामाङ्गल्य प्रथमासनमासोऽप्यमासे पवित्रे पौषमासे पौषमासस्य कृष्णे पक्षे अद्य एकादशम्यायां शुभ पुण्यतिथौ शुभ नक्षत्रयो कर्ण मुहूर्तोपेतायां अमुकामुक गोत्रोत्पन्नाः, अपने अपने गोत्र नाम का उच्चारण करेंगे सभी लोग। वत्स गोत्रोत्पन्नाः योगेंद्र शास्त्री जी महाराजानां सपत्नी को हम रेखादिभ्यः सपत्नी को हम आत्मा सपुत्रस्य सुशांत शर्मोहं विश्व कल्याण हेतुवे विष्णु महायाग कर्मणि सांगतारथ 10 महादान कर्मणि सांगतारथं दान प्रतिष्ठार्थं हिरण्य दक्षिणा यथानां गोत्राय ब्राह्मणाय तुभ्यहं संप्रदधे। जल छोड़ दें, क्षमा प्रार्थना मांगे। संकल्प मात्र हमने जे 10 महादान किए। देखो, गौ दान करनी है, अगर गौ दान करना है असें तो ਲੱਖ 1.5 ਲੱਖ ਰੁਪਇਆ ਚਾਹੀਦਾ ਜੇ ਗਊ ਦਾ ਸੰਕਲਪ ਗਊ ਦਾਨ ਦਾ ਕਰਨਾ ਹੈ, ਠੀਕ ਹੈ ਨਾ? ਕਿਹੜੀ ਗਊ ਦਾਨ ਕਰਨੀ ਚਾਹੀਦੀ? जुवती ना श्रृंगहीनां ना दंतहीनां सवत्सां बहुदुग्धमती वस्त्र संयुतां स्वर्ण श्रृंगीं रौप्य खुरां ताम्र पृष्ठां। ਜਵਾਨ ਵੈ ਗੋ, ਉਹ ਗੋ ਨਹੀਂ ਦਾਨ ਕਰਨੀ ਜਿਹੜੀ ਦੁੱਧ ਨਹੀਂ ਦਿੰਦੀ ਹੈ, ਪਰ ਉਹ ਰਹੀ ਹੈ ਸਿਆਪਾ ਬਣੀ ਹੈ ਪਾਉ ਕਾ। ਮਤਾ ਦੁੱਧ ਦੇਣੇ ਵਾਲੀ ਗਊ ਦਾਨ ਕਰਨੀ ਚਾਹੀਦੀ। ਫਿਰ ਕੰਨੇ ਬੱਛਾ ਹੋਣਾ ਚਾਹੀਦਾ, ਸਵਤਸਾਂ, ਬੱਛਾ ਦੀ ਗਊ ਹੋਣੀ ਚਾਹੀਦੀ। ਬਹੁ ਦੁੱਧਮਤੀ, ਮਤਾ ਦੁੱਧ ਦੇਣੇ ਵਾਲੀ ਹੋਣੀ ਚਾਹੀਦੀ। ਨਾ ਸ਼੍ਰਿੰਗਹੀਨਾਮ ਨਾ ਦੰਤਹੀਨਾਮ, ਨਾ ਦਾ ਕੋਈ ਸਿੰਗ ਟੁੱਟੇ ਦਾ ਵੈ, ਸਿੰਗੇ ਵਾਲੀ ਗਊ ਹੋਣੀ ਚਾਹੀਦੀ। ਸਿੰਗ ਟੁੱਟੇ ਦਾ ਨਹੀਂ ਹੋਣਾ ਚਾਹੀਦਾ, ਕੋਈ ਦੰਦ ਟੁੱਟੇ ਦਾ ਨਹੀਂ ਹੋਣਾ ਚਾਹੀਦਾ। ਸਵਸਤਰ ਜੁਤਾ, ਵਸਤਰ ਕੰਨੇ ਢੱਕੀ ਦੀ ਹੋਣੀ ਚਾਹੀਦੀ ਉਪਰਾ। ਸਵਰਨ ਸ਼੍ਰਿੰਗੀ ਰੋਪੇ ਖੁਰਾਂ ਤਾਮਰ ਪ੍ਰਿਸ਼ਠਾਂ। ਇਹ ਸੁਨਿਆਰੇ ਸਾਡੇ ਵਿੱਚ ਬੈਠੇ ਦੇ ਆ, ਨਿੱਕੇ ਨਿੱਕੇ ਸਿੰਗ ਬਣਾਏ ਦੇ ਹੁੰਦੇ ਸੁੰਨੇ ਦੇਣੇ। ਉਹ ਸਿੰਗੇ ਕੰਨੇ ਸੁੰਨੇ ਦੇ ਸਿੰਗ ਮੜੇ ਦੇ ਹੋਣੇ ਚਾਹੀਦੇ। ਚਾਂਦੀ ਦੇ ਖੁਰ ਹੋਣੇ ਚਾਹੀਦੇ ਗਵਾ ਦੇ ਔਰ ਤਾਂਬੇ ਦੀ ਪਿੱਠ ਹੋਣੀ ਚਾਹੀਦੀ। ਉਹ ਗਊਦਾਨ ਕਰਨੀ ਚਾਹੀਦੀ। ਜ਼ਿੰਦਗੀ ਵਿੱਚ ਇੱਕ ਫਰਾਟੀ ਕਰਨੀ ਸ਼ਾਸਤਰ ਵਿਧੀ ਕਰਨੀ। ਇਹ ਨਹੀਂ ਹੈ ਗਵਾਂਢੀ ਨਾਲ ਲਈ ਆਇਆ, 100 ਰੁਪਇਆ ਦਿੱਤਾ ਉਹਨੇ, ਉਹਦੀ ਗੋ ਆਂਦੀ, ਸੰਕਲਪ ਕੀਤਾ, ਫਿਰ ਗਵਾਂਢੀ। ਉਹ ਸਿਰਫ ਪਖੰਡ ਹੈ, ਡਰਾਮਾ। ਜਿਹੜੀ ਸ਼ਾਸਤਰ ਵਿਧੀ ਹੈ, ਇੱਕ ਫਰਾਟੀ ਕਰਨੀ ਜ਼ਿੰਦਗੀ ਵਿੱਚ। ਔਰ ਇਹ ਵੀ ਨਹੀਂ ਇੱਕੀ ਰੱਖਣੀ ਕਿ ਅੰਤਿਮ ਸਮੇਂ ਦੇਖਣਾ ਸੀ। ਉਹਦਾ ਬੰਦੇ ਦੀ ਆਪਣੀ ਹੋਸ਼ ਨਹੀਂ ਹੁੰਦੀ, ਉਹ ਭਾਵੇਂ ਹੱਥੇ ਹੀ ਭੜਕਾਓ, ਭਾਵੇਂ ਨਹੀਂ ਭੜਕਾਓ। ਜਵਾਨੀ ਵਿੱਚ ਕਿਆ ਕਰੋ ਨਾ, ਜਿਹੜਾ ਇਹ ਦਾਨ ਕਰਨੇ ਜਵਾਨੀ ਵਿੱਚ ਹੋਈ ਸਕੇ, ਗਊਦਾਨ ਸ਼ਾਸਤਰ ਵਿਧੀ ਕਰਨਾ ਕਰਨੀ। ਹੋਈ ਸਕੇ ਥੋੜੀ ਜਿਹੀ ਕੋਈ ਜ਼ਮੀਨ ਅਗਰ ਜਿੰਦਾ ਕੋਈ ਮਤੀ ਮਤੀ ਹੈ, ਸ਼ਹਿਰੇ ਵਿੱਚ ਤੇ ਹੁੰਦੀ ਹੈ ਥੋੜੀ ਥੋੜੀ, ਗ੍ਰਾਂਏ ਵਿੱਚ ਜਿੰਦਾ ਕੋਈ ਮਤੀ ਹੈ, ਥੋੜੀ ਜਿਹੀ ਕੋਈ ਦਾਨ ਕਰਨੀ ਚਾਹੀਦੀ ਪ੍ਰਿਥਵੀ, ਠੀਕ ਹੈ ਨਾ? ਤੇ ਇਹ ਚੀਜ਼ਾਂ ਦਾਨ ਕਰਨੀਆਂ ਚਾਹੀਦੀਆਂ। ਤੇ ਇਹ ਅਸੀਂ ਕਿਤੇ ਦਸ਼ ਮਹਾਦਾਨ, ਠੀਕ ਹੈ? ਦੁਗਾ ਅੰਗ ਹੋਇਆ। पहले पाप पाप घट दान, दुगा यह दश महादान। अब हम करेंगे प्रायश्चित स्नान और प्रायश्चित हवन। सभी लोग हाथ खोल के बैठेंगे। पंडित जी थोड़ा थोड़ा आपके ऊपर जल का सिंचन करेंगे या औषधियां जो भी हैं, उनका सिंचन करेंगे। तो आपने वो जो आपके हाथों पे पड़ेगा, आपने शरीर को लगाना है, गंगा माता का ध्यान करना है। बैठे बैठे जहां पे आपको स्नान करवाएंगे हम वेद मंत्रों के द्वारा। संकल्पः। ॐ विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञा प्रमाणस्य अद्य ब्राह्मणोऽनुधृतिये प्रारार्थे श्रीश्वेद्भाराकल्पे देवस्य मन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथम चरणे भूर्लोके जम्बूद्वीपे भारतवर्षे भारतखण्डे आर्यावर्तान्तर्गतदेशे कुमारिकाक्षेत्रे बुद्धवतारे षष्टि संवत्सराणां मध्ये कालयुक्तनाम्नि संवत्सरे उत्तरायणे गते चन्द्रे दक्षिणायणे सूर्ये महामाङ्गल्यप्रदमासनमासुत्वे पुण्यपवित्रे पौषमासे कृष्णे पक्षे अद्य सफला एकादशम्यायां शुभपुण्यतिथौ शुभनक्षत्रयो करणमुहूर्तोपेतायां वत्सगोत्रोत्पन्नाः योगेन्द्र शास्त्री महाराजानां सपत्नी गोहं रेखादिव्याः सपत्नी गोहमात्मना सपुत्रस्य सुशांत शर्मोहं विश्वकल्याण हेतवे विष्णु महायाकर्मणि साङ्गतारथम् अद्य गणपति पूजन पूर्वकं प्राश्चित स्नानं प्राश्चित होमं कर्मम् अहं भयं संभोज कुर्मः। जल छोड़ दें। पुनः संकल्प दे दें। ओम तत्सद्य मासनमासोत्वे मासे पवित्रे पौष मासे कृष्णे पक्षे एकादशम्यायां शुभ पुण्यतिथौ शुभ नक्षत्रयो कर्ण मुहूर्तोपेतायां वत्स गोत्रोत्पन्नाः जोगेन्द्र शास्त्री जी महाराजानां सपत्नी गुहां सपुत्र सहितस्य विष्णु महायाकर्मणि सांगतार्थं प्राश्चितांगत्वेन शिरो मुण्डनं दतदावनं दशविध स्नानादि च अहं करिष्ये। छोड़ दो। अतः शिरो मुण्डनं, तो ਯੱਗੇ ਵਿੱਚ ਬੋਣਾ ਵੈ ਤੇ ਸ਼ਿਰੋ ਮੁੰਡਣ ਵੀ ਕਰਵਾਣੇ ਚਾਹੀਦੇ। ਟਿੰਡ ਕਢਵਾਉਣੀਆਂ ਚਾਹੀਦੀਆਂ, ਕਿਉਂਕਿ ਸਾਡੇ ਵਾਲ ਕਈ ਸਾਡੀ ਸੂਤਕ ਪਾਤਕ ਵਿੱਚ ਆਏ ਦੇ ਹੁੰਦੇ ਆ, ਤਾਂ ਕਰੀਏ ਸਿਰੋਂ ਮੁੰਡਣ ਹੁੰਦਾ, ठीक है ना? अपने अपने सिर के ऊपर से हाथ लगा दें। ओम यानि कानि च पापानि ब्रह्म हत्या समानि च केशानाश्रितं तिष्ठन्ति तस्मात् केशान् वहाम्यहम्। दत्तदावनम्। ॐ आयुर्बलम्। ॐ आयुर्बलं यशोवर च प्रजा पशु वसूनि च ब्रह्म प्रज्ञां च मेधां च त्वन्नो देहि वनस्पते। मुखं दुर्गन्धनाशाय दत्तानाश्च विशुद्धये षष्टिवर्णा च गात्राणां कुर्वन्तेऽहं दत्तदावनम्। यज्ञ भस्म स्नानम। हाथ खोल के रखेंगे सभी लोग। पंडित जी, खड़े होइए सारे। ओम, हाथ में दे दे महाराज जी को। ओम अग्निरिति भस्मं, वायुरिति भस्मं, जलमिति भस्मं, स्थलमिति भस्मं, भयोमिति भस्मं। ओम ईशाना सर्वविद्यानां ईश्वरा सर्वभूतानां ब्रह्माधिपति ब्राह्मणोधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। ओम ईशानाय नमः शिरसि। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय नमः मुखे। ॐ अघोरेभ्यो घोरेभ्यो घोरगोत्रेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। अमघोराय नमः हृदये। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कल्विकरणाय नमो नमः वामदेवाय नमः गुह्ये। ॐ सद्यो यातं प्रपद्यामि सद्यो याताय वे नमो नमः। भवे भवे नाति भवे भवस्य मा भवोद्भवाय नमः। ॐ सद्यो याताय नमः पादयो। ॐ सर्वपापहरं भस्मं दिव्यज्योति समप्रभं सर्वक्षेमकरं पुण्यं ग्रहण परमेश्वर नमः सर्वङ्गेषु। शुद्धोदकं समर्पयामि। गोमयग्रहणम्। ॐ अग्रगण्यां लोतराणाम् औषधीनां रसस्वने तासाभिख्वा पत्रिणां पवित्रं कायशोधनं जन्मे रोगा च शोकाश्च पापमेहरं गोमयम्। तद् सूर्य गोमय दर्शनम्। ॐ मानसोके तनये मान आयुधि मानो गोघुमानो अश्वे भुरीरिगः मानो मेरा रुद्रवामिनो। ॐ गन्धद्वारं दुराधर्षां नित्यपुष्टां गरिष्ठमीम् ईश्वरीं सर्वभूतानां तामिहोपभजे श्रियम्। शुद्धोदकस्नानीयं समर्पयामि। मृत्तिकाग्रहणम्। ॐ अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरे मृत्तिके हरं मे पापं जन्मयकाश्च सञ्चितम्। उत्तरासि वराहेण कृष्णेन शतबाहुना मृत्तिके हरं मे पापं जन्मयः दुष्कृतं कृतं त्वया हतेन पापेन सर्वपापे प्रमुच्यते। स्नानम्। ॐ विष्णुर्विचक्रमे त्रेधानि ददे पदं समूढमस्य पागुं स्वाहा। शुद्धोदकस्नानीयम्। ॐ देव सत्त्वा सवितोः प्रसवे अश्विनोर्बाहुभ्याम्। गोमूत्रस्नानम्। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। शुद्धोदकं समर्पयामि। ॐ देव सत्त्वा सवितोः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम्। पयः स्नानम्। ॐ पयः पृथिव्यां पयोऽखदिषु पयो दिव्यन्तरिक्षे पयोदाः पयस्वतीः प्रदिशः सन्तु मयम्। पयः स्नानं समर्पयामि। शुद्धोदकं समर्पयामि। ॐ देव सत्त्वा सवितोः प्रसवे अश्विनोर्बाहुभ्यां उष्ण हस्ताभ्यां दधिस्नानम्। ॐ दधिक्रावणो अकारिघं जस्नोरस्य वस्य वाजिनः सुरविनो मोघकरत्प्रण आयुगुङ्घितारिघत। दधिस्नानं समर्पयामि। शुद्धोदकं समर्पयामि। ॐ देव सत्त्वा सवितोः प्रसवे अश्विनोर्बाहुभ्यां उष्ण घृतस्नानम्। ॐ घृतं मामिक्षे घृतमस्य योनिघृते श्रितो घृतं वस्यताम अनुक्वधमावह माध्वयसु स्वाहा घृतं ऋघवक्षिहव्यम्। शुद्धोदकं समर्पयामि। ॐ देव सत्त्वा सवितोः प्रसवे अश्विनोर् बाहुभ्यां उष्णो हस्ताभ्यां कुशोदकम्। ॐ देव सत्त्वा सवितोः प्रसवे अश्विनोर्बाहुभ्यां उष्णो हस्ताभ्यां शुद्धोदकं हस्ताभ्यां अंग प्रोक्षणं समर्पयामि। अपने अपने अंग साफ कर दें। अथ प्राश्चित होमः।